देव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। ओम श्री राधा कृष्णाभ्याम नमः। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवते प्रथम स्कंधे अथ नवमो अध्यायः। सूत उवाच इति भीतः प्रजाद्रोहात् सर्वधर्मविवेत्सया ततो विनशनं प्रागात् यत्र देवव्रतोपतत् तदा ते भ्रातरः सर्वे सदस्यैः स्वर्णभूषितैः अन्वगच्छन् रथैर्विप्रा व्यासधौम्यादयस्तथा भगवानपि विप्रर्षे रथेन स धनञ्जयः सत्रैर्व्यरोचत नृपः कुबेर इव गुह्यकैः दृष्ट्वा निपतितं भूमौ देवश्च्युतमिवाममर दृष्ट्वा निपतितं भूमौ देवश्च्युतमिवामरं प्रणेमुः पाण्डवा भीष्मं सानुगाः सहचक्रिणा। तत्र ब्रह्मर्षयः सर्वे देवर्षयश्च सत्तम राजर्षयश्च तत्रासन् द्रष्टुं भरतपुङ्गवं पर्वतो नारदो धौम्यो भगवान् बादरायणः बृहदश्वो भरद्वाजः सशिष्यो रेणुकासुतः वसिष्ठ इन्द्रप्रमदः त्रितोग्रतशमदोषितः कक्षीवान् गौतमोत्रिश्च कौशिकोऽथ सुदर्शनः अन्ये च मुनयो ब्रह्मरातादयो मलाः शिष्यैरुपेता आजग्मुः कश्यपाङ्गिरसादयः तान् समेतान् महाभागान् उपलभ्य वसुत्तमः पूजयामास धर्मज्ञो देशकालविभागवित् कृष्णं च तत्प्रभावज्ञे आसीनं जगदीश्वरं हृदयस्थं पूजयामास माययोपात्तविग्रहं पाण्डुपुत्रानुपासीनान् प्रश्रय प्रेमसङ्गतान् अभ्याश्चष्टानुरागास्त्रैरन्ध्रीभूतेन चक्षुषा अभ्याचष्टानुरागास्त्रैरन्ध्रीभूतेन चक्षुषा अहो कष्टमहोन्याय्यं यद्यूयं धर्मनन्दनाः जीवितुं नार्हथ क्लिष्टं विप्रधर्माच्युताश्रयाः संस्थिते अतिरथे पाण्डौ प्रथा बालप्रजावधूः युष्मत्कृते बहून् क्लेशान् प्राप्ता तोकवती मुहुः सर्वं कालकृतं मन्ये भवतां च यद् प्रियं सपालो यद्वशे लोके वायोरिव घनावलिः यत्र धर्मश्रुतो राजा गदापाणिर्वृकोदरः कृष्णो स्त्रीगाण्डीवं चापं सुहृत् कृष्णस्ततो विपत् न ह्यस्य कर्हिचिद्राजन् पुमान् वेदविधेत्सितं यद्विजिज्ञासया युक्ता मुह्यन्ति कवयोऽपि हि तस्मादिदं दैवतन्त्रं व्यवस्य भरतर्षभ
तस्यानुविहितो नाथ पाहि प्रजाः प्रभो। एष वै भगवान् साक्षात् अद्यौ नारायणः पुमान् मोहयन् मायया लोकं गूढश्चरति वृष्णिषु। अस्यानुभावं भगवान् वेदगुह्यतमं शिवः देवर्षि नारदः साक्षात् भगवान् कपिलो नृपः। यं मन्यसे मातुलेयं प्रियं मित्रं सुहृत्तमम् अकरोः सचिवं दूतं सौहृदादथ सारथिं सर्वात्मनः समदृशो यद्वयस्यानहङ्कृतेः तत्कृतम् अतिवैषम्यं निर्वद्यस्य न क्वचित्। तथाप्य एकान्तभक्तेषु पश्य भूपानुकम्पितं यस्मिन् सुस्त्यजतः साक्षात् कृष्णो दर्शनमागतः। भक्त्यावेश्य मनो यस्मिन् वाचायन्नाम कीर्तयन् त्यजन् कलेवरं योगी मुच्यते कामकर्मभिः। सदैव देवो भगवान् प्रतीक्षतां कलेवरम्। सदैव देवो भगवान् प्रतीक्षतां कलेवरं यावदिदं हिनोम्यहं प्रसन्नहासारुणलोचनोल्लसन् मुखाम्बुजो ध्यानपथश्चतुर्भुजः। सूत उवाच युधिष्ठिरस्तदा कर्णे शयानं सरपञ्जरे अपृच्छद्विविधान् धर्मान् नृषीणां चानुशृण्वतां पुरुषस्वभावविहितान् यथा वर्णं यथाश्रमं वैराग्यारोगपादिभ्याम् आम्नातो भयलक्षणान् वैराग्यरागोपाधिभ्यां माम्नातो भयलक्षणान् दानधर्मान् राजधर्मान् मोक्षधर्मान् विभागशः स्त्रीधर्मान् भगवद्धर्मान् समासव्यासयोगतः धर्मार्थकाममोक्षाश्च सहोपायान् यथा मुने नानाख्यानेतिहासेषु वर्णयामास तत्त्ववित्। धर्मं प्रवदत्तस्तस्य सकालः प्रत्युपस्थितः यो योगिनश्छन्दमृत्युर्वाञ्छितस्तोत्तरायणः तदुपसंहृत्य गिरः सहस्रेण विमुक्तसङ्गं मन आदिपुरुषे कृष्णे लसत्पीतपटे चतुर्भुजे पुरः स्थिते मीलितदृग्व्यधारयत् विशुद्धया धारण्या हता शुभस्तदीक्षयैवाशु गतायुधव्यथः निर्वृत्तसर्वेन्द्रियवृत्तिविभ्रमः तुष्टावजन्यं विसृजन् जनार्दनम्। श्री भीष्म उवाच इतिमतिरूपकल्पिता वितृष्णा भगवती सात्वतपुङ्गवे विभूम्नि स्वसुखम् उपगते क्वचिद् विहर्तुं प्रकृतिम् उपेयुषि यद्भवप्रवाहः त्रिभुवनकमनं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुरलककुलावृतान्नाब्जं विजयसखेरतिरस्तु मेनवद्या युधितुरगरजो विधूम्रविश्वकचलुलितश्रमवार्यलङ्कृतास्ये मम निशीतशरैर्बविद्युल्लसितैर्भूषितां
विद्यमानत् वचि क्लेशित कवचेस्तु कृष्ण आत्मा। सपदि सखी वचो निशम्य मध्ये निज पर्योर्वलयो रथं निवेश्य स्थितवती परसैनिकायुरक्षणा हृतवती पार्थ सखे रतिर्ममास्तु व्यपहित प्रतनामुखं निरीक्ष्य स्वजनवधाद्विमुखश्च दोषबुद्ध्या कुमतिमहरदात्मविधया यश्चरणरतिः परमस्य तस्य मेस्तु स्वनिगमं पहाय मतप्रतिज्ञा मृतमधिकर्तुं बप्लुतो रथस्थः धृतरथचरणोभ्ययाच्च लद्गुर् हरिरिव हन्तुमिभं गतोत्तरीयः सितविशिखहतो विशीर्णदंसः क्षतजपरिप्लुत आततायिनो मे प्रसभमभिससार मदवदार्थं स भवतु मे भगवान् गतिर्मुकुन्दः विजयरथकुटुम्ब आत्ततोत्रे धृतहैरश्मिनि तच्छ्रियेक्षणीये भगवति रतिरस्तु मे मुमूर्षोर्यमिः निरीक्ष्य हतागताः स्वरूपम् ललितगतिविलासवल् गुहाश प्रणय निरीक्षण कल्पितोरुमानाः कृतमनुकृतवत्य उन्मदान्धाः प्रकृतिमगन किल यस्य गोपवध्वः मुनिगणनृपवर्यसङ्कुलेन्तः सदसि युधिष्ठिरराजसूय येषाम् अर्हणमुपपेद ईक्षणीयो मम गोचर एष आविरात्मा तमिमहमजं शरीरभाजां हृदि धिष्ठितम् आत्मकल्पितानां प्रतिदृशमिव नैकधार्कमेकं समधिगतोऽस्मि विधूतभेदमोहः। सूत उवाच कृष्ण एवं भगवती मनोवाग्दृष्टिवृत्तिभिः आत्मन्यात्मानमावेश्य शोन्तः श्वास उपारमत सम्पद्यमानमाज्ञाय भीष्मं ब्रह्मणि निष्कले सर्वे बभूवुस्ते तूष्णीं भयांसि उदिनात्यये तत्र दुन्दुभयो नेदुर्देवमानौ वादिताः सशंसुः साधवो राज्ञां खात्पेतुः पुष्पवृष्टयः तस्य निर्हरणादिने सम्परे तस्य भार्गव युधिष्ठिरः कारयित्वा मुहूर्तं दुःखितोऽभवत् तुष्टुवुर्मुनयो हृष्टाः कृष्णं तद्गुह्यनाभभिः तुष्टुवुर्मुनयो हृष्टाः कृष्णं तद्गुह्यनामभिः ततस्ते कृष्णहृदयाः स्वाश्रमान् प्रययुः पुनः ततो युधिष्ठिरो गत्वा सह कृष्णो गजाह्वयं पितरां सान्त्वयामास गान्धारीं च तपस्विनीं पित्रा चानुमतो राजा वासुदेवानुमोदितः चकार राज्यं धर्मेण पितृपैतामहं विभुः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथम स्कन्धे युधिष्ठिर राज्य प्रलम्भो नाम नवमो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ दशमो अध्यायः। शौनक उवाच हत्वा
बुद्धिस्प्रद आततायिनो युधिष्ठिरो धर्मभृतां वरिष्ठः सहानुजैः प्रतिवरुद्धभोजनः कथं प्रवृत्तः किं कारयसि ततः। सूत उवाच वंशं कुरुर्वंशदवाग्निर्हृतं संरोहयित्वा भवभावनो हरिः निवेशयित्वा निजराज्ये ईश्वरो युधिष्ठिरं प्रीतमना बभूवः निशम्य भीष्मोक्तमथाच्युतोक्तं प्रवृत्य विज्ञानविधूतविभ्रमः सशास गामेन्द्र इवाजिताश्रयः परिध्युपान्ता मनुजानुवर्तितः कामं ववर्ष पर्जन्यः सर्वकामदुघामही शिशिचुः स्मव्रजान् गावः पयशोधस्वतिर्मुदा नद्यः समुद्रा गिरयः शवनस्पतिविरुधः फलन्त्योषधयः सर्वाः काममन्वृतुतस्य वै नाधयो व्याधयः क्लेशा दैवभूतात्महेतवः अजातशत्रा बभवन् जन्तूनां राज्ञी कर्हिचित् उषित्वा हस्तिनपुरे मासान् कतिपयान् हरिः सुहृदां च विशोकाय स्वशुश्च प्रियकाम्यया आमन्त्र्य चाभ्यनुज्ञातः परिष्वज्याभिवाद्यतम् आरुरोह रथं कैश्चित् परिष्वक्तोऽभिवादितः सुभद्रा द्रौपदी कुन्ती विराटतनया तथा गान्धारी धृतराष्ट्रश्च युयुत्सुर्गौतमो यमौ भ्रकोदरश्च धौम्यश्च स्त्रियो मत्सुतादया न सेहिरे विमुह्यन्तो विरहं सारङ्गधन्वनः सत्सङ्गान्मुक्तदुः सङ्गो ह्यतुं हातुं नोत्सहते बुधः कीर्त्यमानं यशो यस्य सकृदा कर्ण्यरोचनम् तस्मिन्यस्तधियः पार्थाः सहेरन् विरहं कथं दर्शन स्पर्श संलाप शयनासन भोजनैः सर्वे ते निमिषैरक्षैस्तमनद्रुतचेतसः वीक्षन्ता स्नेहसम्बद्धा विचेलुस्तत्र तत्र न्यरुन्धन्नुद्गलद् बाष्प मौत्कण्ठया देवकी सुते नृत्यात्यगारान्नो भद्रम् इति स्याद् बान्धवस्त्रियः मृदङ्गशङ्खभैर्यश्च वीणापडवगोमुखाः धुन्धुर्यानकघण्टाद्या नेदुर्दुन्दुभयस्तथा प्रासादशिखरारूढाः कुरुनार्यो दिद्रक्षया बभ्रसुः कुसुमैः कृष्णं प्रेमव्रीडास्मिते क्षणाः सितात् पत्रं जग्राह मुक्तादां विभूषितं रत्नदण्डं गुणाकेशः प्रियः प्रियतमस्यः उद्धवः सात्यकिश्चैव व्यजने परमाद्भुते विकीर्यमाणः कुसुमै रेजे मधुपतिः पथि अश्रूयन्ताशिषः सत्यास्तत्र तत्र द्विजेरिताः नानुरूपानुरूपाश्च निर्गुणस्य गुणात्मनः अन्योन्यमासीत् सञ्जल्प उत्तम श्लोकचेतसां कौरवेन्द्रपुरस्त्रीणां सर्वश्रुति मनोहरः स वै किलायं पुरुषः पुरातनो य एक आसीद् विशेष आत्मनि
अग्रे गुणेभ्यो जगदात्मनीश्वरे निमीलितात्मन्यसि सुप्तशक्तिषु सा एव भूयो निजवीर्यचोदितां स्वजीवमाया प्रकृतिं शिरक्षतीम् अनामरूपात्मनि रूपनाम्नि विधित्समानोऽनुससार शास्त्रकृत् स वा अयं यत् पदमत्र शूरयो जितेन्द्रिया निर्जितमातरीश्वनः पश्यन्ति भक्त्युत्कलितामलात्मना नन्वेषसत्वं परिमार्ष्टुमर्हति स वा अयं सख्यनुगीतसत्कथो वेदेषु गुह्येषु चागुह्यवादिभिः स एक ईशो जगदात्मलीलया सृजत्यवत्यत्ति न तत्र सज्जते यदा ह्यधर्मेण तमोधियो नृपा जीवन्ति तत्रैषि हि सत्त्वतः किल धत्ते भगं सत्यमृतं दयायशो भवाय रूपाणि दधद्युगे युगे अहो अलं श्लाघ्यतमं यदोकुलम् अहो अलं पुण्यतमं मधोर्वनं यदेष पुंसां वृषभः श्रेयः पतिः स्वजन्मना चङ्क्रमणेन चाञ्चति अहो वत्स्वर्यशस्तिरस्करी कुशस्थली पुण्ययशस्करी भुवः पश्यन्ति नित्यं यदनुग्रहेषितं स्मितावलोकं स्वपतिं स्म यत्प्रजाः नूनं व्रतस्नानहुता दिनेश्वरः समर्चितो ह्यस्य गृहीतपाणिभिः पिबन्ति याः सखिधरामृतं मुहुर्व्रजस्त्रियः सम्मुहुर्यदाशयाः या वीर्यशुल्केन हृताः स्वयंवरे प्रमथ्य चैद्य प्रमुखान् हि सुष्मिणः प्रद्युम्न साम्बाम्ब सुतादयो परा याश्चाहृता भौमवधे सहस्रशः एताः परं स्त्रीत्वं पास्तपेशलम् निरस्तशौचं बत साधु कुर्वते या संग्रहात् पुष्करलोचनः पतिर्न जात्वपैत्याहृतिभिर्हृदि स्पृशन् एवं विधा गदन्तीनां सगिरः पुर्योषितां निरीक्षणेनाभिनन्दन सस्मितेन ययौ हरिः अजातशत्रुः प्रतनाम् गोपीथाय मधुद्विषः परेभ्यः शङ्कितः स्नेहात् प्रायुङ्क्त चतुरङ्गिणीम् अथ दूरागतान् छौरिः कौरवान् बिरहातुरान् सन्निवर्त्य दृढं स्निग्धान् प्रायात् स्वनगरीं प्रियैः कुरुजाङ्गलपाञ्चालान् शूरसेनान् शयामुनान् ब्रह्मावर्तं कुरुक्षेत्रं मत्स्यान् सारस्वतानथ मरुधन्मतिक्रम्य सौवीराभिरयोः परान् आनर्तान् भार्गवोपागाच्छ्रान्तबाहो मनाग्विभुः तत्र हतत्रै हरिः प्रत्युद्यतार्हणः तत्र हतत्रैर् हरिः प्रत्युद्यतार्हणः सायं भेजे दिशं पश्चात् कविष्ठो गां गतस्तदा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथम स्कन्धे नैमिषेयोपाख्याने श्रीकृष्णद्वारकागमनं नाम 10वां अध्यायः। बोलो वृंदावन बिहारी लाल की जय, सुखदेव जी महाराज की जय, व्यास जी महाराज की जय, अपने गुरु माता पिता की जय, आज के आनंद की जय। जय जय श्री सीताराम, जय जय श्री राधे, हर हर महादेव। त्वदीयं वस्तु गोविंदं तुभ्यमेव समर्पितम्।